ओं नमो भगवते वासुदेवाय। नारायणाखिलगुरो भगवन्नमस्ते। भगवन्नमस्ते भगवन्नमस्ते भगवन्नमस्ते। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तून्यपि सुलभतया हस्तलब्धे यदन्यते तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्तेव पुरुति बहुशः श्रूयते व्यासवाक्यं तत्स्वच्छद्वाद्यदच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलधरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामि क्षणाख्यां तेनैवोधेति लीना प्रकृतिरसति कल्पापि कल्पाधिकाले तस्या संशुद्धमंशं कमपि सत्वरूपं सत्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधरललितकला यावलीकेलिकारं लावण्यसैकसारं सुकृतिजनदर्शां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। कष्टाते सृष्टिचेष्टा बहुतर भवखेधवः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवा कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैः च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्थं निःशेषलभ्यो निरवधिकपलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटीधृममभिलषति व्यर्थमर्थिव्रजोऽयम्। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्मात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभग्याः त्वञ्चात्मा राम ये वेत्यतुलगुणगणाधारशौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैचोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि। ॐ नमो भगवते वासुदेवाय। नारायणाखिलगुरो भगवन्नमस्ते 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 भगवन्नमस्ते। 54వ దశకం కాళీయ విషవాధితానాం గోగోపానాం ఉజ్జీవనం త్వత్సేవోత్కసౌభరిర్నామ పూర్వం కాళింద్యంతర్ద్వాదశాబ్దం తపస్యన్ మీనవ్రాతే స్నేహవాన్ భోగలోలే తార్క్ష్యం సాక్షాదైక్షతాగ్రే కదాచిత్ त्वद्वाहन्तं सक्षुधं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता। तस्मिन् काले कालीयः क्ष्वेलदर्पात् सर्पारातैः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तद्धुरापम्पयोगात्। घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्याद्रं त्वन्मनस्तेन जातम्। काले तस्मिन्नेकदासीरपाणिं मुक्तायाते यामुनङ्काननान्तं त्वय्युद्धाम ग्रीष्मभीष्मोष्मतप्ताः गोगोपाला व्यापिभन् श्वेलतोयम्।
नश्यज्जीवान् विच्युतांक्ष्माथलेतान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्बोवर्षिभिः श्रीकटाक्षैः किञ्जातो हर्षवशाधिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् धृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षभाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं श्वेलवेगो मुकुन्देत्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहाधिनाथ. दशकं 55 कालिय मर्दनम्. अथवारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिथतीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परीक्षुभितभ्रमितोदरवारिणि नादभरैः उदकादुदगादुरगाधिपतिस्त्वधुपान्तमशान्तरुषान्धमनाः फणशृङ्गसहस्रविनिसृमरज्वलदग्निकणोग्रविशाम्बुधरं पुरतः फणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविशस्वशनोष्मभरः स महाभुजगः परिदश्य भवन्तमनन्तबलं परिवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासु शुजीवभरं फणिबन्धनमाशु विमुच्य जवादुदगम्यतः सजुषा भवथा अधिरुह्य ततः फणिराजफणान्ननृते भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयो पवृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यतिमारुतगेहपते परिपाहि समां त्वमदान्तगदात् त्वयि नृत्यतिमारुतगेहपते परिपाहि सतां त्वमदान्तगदात्. दशकं 56 कालिय अनुग्रहः. रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितधुन्धुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यधमुष्य शिरोहरे परिविहाय तदन्नुतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरताः करतालमनोहरम् त्वधवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपथाववसीदति सन्नताः तधबलास्तव माधवपादयोः अयि पुरैव चिराय परिष्टुतत्वधनुभावविलीनहृदो हिताः मुनिभिरप्यनवाप्यपतैस्तवैर्नुनुविरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकन प्रविखसत्करुणाकुलचेतसा फणिपतिर्भवदाच्युतजीवितस्त्वयि समर्पितमूर्तिरवानमत्
రమణకం వ్రజవారిధిమధ్యగం ఫణిరిపుర్న కరోతి విరోధితాం ఇతి భవద్వచనాన్యతిమానయన్ ఫణిపతిర్నిరగాదురగైః సమం फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तडगदैः प्रमदाश्रुविमिश्रितैः समगतास्वजनैर्दिवसावधौ निशिपुनस्तमसः व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्दसमन्ततः प्रबुधितानथ पालय पालयेत्तुदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथमहानलं किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मेघदान् इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मेघदान्। ॐ नमो भगवते वासुदेवाय नारायणाखिल गुरो भगवन्नमस्ते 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 भगवन्नमस्ते। दशकं 69 रासक्रीडा केशपाशधृतपिञ्छिका वितति सञ्चलन् मकरकुण्डलं हारजालवनमालिकाललितमङ्गरागघनसौरभं पीतचेल्लधृतकाञ्चिकाञ्चितमुदञ्चदंशुमणिनूपुरं रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले थपरिमण्डले अन्तरासकलसुन्दरी युगलमिन्दिरा रमणसञ्चरन् मञ्जुलान्तदनुरासकेलिमहि कञ्जनाभसमुपादधाः वासुदेव तव भासमानमिह रासकेलिरससौरभं दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियतिवेगतोत्थसुरमण्डली वेणुनादकृततानधानकलगानरागगतियोजना लोभनीयमृदुपादपातकृततालमेलनमनोहरं पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरं श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तने थललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मधेन कृतपुष्पवर्षमलमुन्विशद्धिविशदाङ्कुलं चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलं स्विन्नसन्नधनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव कान्तिभारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारघनसौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुपुलकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलं पुण्यपूरनिधिरन्ववाप तव भूगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य धदुरङ्गनाः किमुन सम्मधोन्मददशान्तरं गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्मसम्मदरसाकुलाः सदसि केवलन्ननुधुरङ्गनाः नाविदन्नपि च नीविकाङ्गिमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकन्दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसंमृदितनिर्मलाङ्गनवघर्मलेश सुभगात्मनां मन्मथा सहनचेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिराधधित्थमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरभलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिं व्यधाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी
शतविमोहनं कामिनीरितिः यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवङ्कमपि योगिगम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि मां भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहितां भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहितां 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 ॐ नमो भगवते वासुदेवाय नारायणाखिल गुरो भगवन्नमस्ते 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 दशकं 100 केशादिपाद वर्णनम् अग्रे पश्यामि तेजो निबिडधरगला यावलीलोभनीयं पीयूषाप्लावितो हन्ददनुददुदरे दिव्यकैशोरवेशं तारुण्यारम्भरम्यं परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतन्नारदाध्यैर्विलसदुपनिषत्सुन्दरी मण्डलैश्च नीलाभङ्कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोत्तं साभिरामं वलयितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारस्रङ्विनीतं तव पृथकभरीभारमालोकयेऽहं स्निग्धश्वेधोर्ध्वपुण्ड्रामपि च सुललितां फालभालेन्दुवीथीम् हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपारिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलधलाखारमामुग्धतारं कारुण्यालोकलीलाशिशिरितभुवनं क्षिप्यतां मय्यनाथे उत्तुङ्गोल्लासिनासं हरिमणिमुकुरप्रोल्लसद्गण्डपाली व्योलोलत्कर्णपाशाञ्चितमकरमणिकुण्डलद्वन्द्वदीप्रम् उन्मीलद्धन्तपङ्क्तिस्फुरधरुणतरच्छायबिम्बाधरान्तः प्रीतिप्रस्यन्दिमन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवालेनोपात्तां वेणुनालीं प्रसृतनखमयूखाङ्गुलीसङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीथीम् उत्सर्पत्कौस्तुभश्रीततिभिररुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं तरलतरसमुद्धिप्रहारप्रतानं नानावर्णप्रसूनावलिकिसलयिनीं वन्यमालां विलोलल्लोलम्बां लम्बमानां उरसितव तथा भावये रत्नमालाम् अंगे पंचांगरागैः अतिशयविकसत् सौरभाकृष्टलोकं लीनानेकत्रिलोकी वितथिमपि कृशां बिभ्रतं मध्यवल्लीं शक्राश्मन्यस्ततप्तोज्ज्वलखनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मिस्फुटमणिरशना किङ्किणीमण्डितं त्वाम् ऊरु चारु तवोरु घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तात् न्यसनधृतसमस्तार्थपाली समुद्गच्छायं जानुद्वयं च क्रमपृथुलवनोज्ञे च जङ्घे निषेवे मञ्जीरं मञ्जुनाथैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत् प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकरज्योत्स्नया चाश्रितानां सन्तापध्वान्तहन्त्रीं ततिमनुकलये मङ्गलाम् अङ्गुलीनाम्
योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो कृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीं कृत्वा तस्याः निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह गुरुतामायुरारोग्यसौख्यं स्फीतं लीलावतारैः इदमिह गुरुतां तस्याः आयुरारोग्यसौख्यं स्फीतं लीलावतारैः इदमिह गुरुतां तस्याः आयुरारोग्यसौख्यम् नारायण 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 ओं नमो भगवते वासुदेवाय नारायणाखिल गुरो भगवन्नमस्ते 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 सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् ओं नमो भगवते वासुदेवाय नारायणाखिल गुरो भगवन्नमस्ते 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 भगवन्नमस्ते।